जय बोलो गणेश महाराज की जय। श्री गणेश पंचरत्नम। मुदाकराक्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नतासुवासुनाशकं नमामि तं विनायकम्। नतेतरातिभीकरं नवोदितार्कभास्वरं नमस्सुरारिनिर्जरं नताधिकापदुद्धरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परापरं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरे तरोधरं वरं वरे भवक्त्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहम् प्रजापति प्रभातके हृदि स्मरं गणेश्वरम्। अरोगताम् अदोषतां सुहासितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। इति श्री आदिशङ्कराचार्य कृतं गणेश पञ्चरत्नं। जय बोलो गणेश महाराज की जय। जय बोलो गणेश महाराज की जय। जय बोलो गणेश महाराज की जय। आप।